अथ शिवमानस पूजनम् रत्नैः कल्पितमासनम् हिमजलैः स्नानम् च दिव्यांबरम् नानारत्न विभूषितम् मृगमदम् मोदांकितम् चंदनम् जाति चंपक बिल्वपत्र रचितम् पुष्पम् च धूपम् तथा दीपम् देवदयानिधि पशुपते हृत्कल्पितम् गृह्यताम् सौवर्णे नवरत्नखण्डरचिते पात्रे घृतम् पायसम् भक्ष्यम् पञ्चविधम् पयोदधियुतम् रम्भाफलम् पानकम् शाकानामयुतम् जलम् रुचिकरम् कर्पूरखण्डोज्ज्वलम् तम्बूलम् मनसा मया विरचितम् भक्त्या प्रभो स्वीकुरु छत्रम् चामरयोर्युगम् व्यजनकम् चादर्शकम् निर्मलम् वीणा भेरिमृदङ्गका हलकला गीतम् च नृत्यम् तथा साष्टाङ्गम् प्रणतिः स्तुतिर्बहुविधा ह्येतत् समस्तम् मया सङ्कल्पेन समर्पितम् तव विभो पूजा गृहाण प्रभो आत्मा त्वं गिरिजा मतिः सहचरा प्राणा शरीरं गृहं पूजा ते विषयोपभोगरचना निद्रा समाधिस्थितिः संसारः पतयोः प्रदक्षिणविधिः स्तोत्राणि सर्वाङ्गिरो यद्यत् कर्म करोमि तत्तदखिलं शम्भो तवाराधनम् करचरणकृतं वा कायजं कर्मजं वा श्रवणनयनजं वा मानसं वापराधम् विहितमविहितं वा सर्वमेतक्षमस्व जय जय करुणाब्धे श्रीमहादेव शम्भो। इति श्रीमत्शङ्कराचार्य विरचिता शिवमानस पूजा समाप्ता। रत्नैः कल्पितमासनम् हिमजलैः स्नानम् च दिव्यांबरम् नानारत्न विभूषितम् मृगमदम् मोदांकितम् चंदनम् जाति चंपक बिल्वपत्र रचितम् पुष्पम् च धूपम् तथा दीपम् देवदयानिधि पशुपते हृत्कल्पितम् गृह्यताम् सौवर्णे नवरत्नखण्डरचिते पात्रे घृतम् पायसम् भक्ष्यम् पञ्चविधम् पयोदधियुतम् रम्भाफलम् पानकम् शाकानामयुतम् जलम् रुचिकरम् कर्पूरखण्डोज्ज्वलम् तम्बूलम् मनसा मया विरचितम् भक्त्या प्रभो स्वीकुरु छत्रम् चामरयोर्युगम् व्यजनकम् चादर्शकम् निर्मलम् वीणा भेरिमृदङ्गका हलकला गीतम् च नृत्यम् तथा साष्टाङ्गम् प्रणतिः स्तुतिर्बहुविधा ह्येतत् समस्तम् मया सङ्कल्पेन समर्पितम् तव विभो पूजा गृहाण प्रभो आत्मा त्वं गिरिजा मतिः सहचरा प्राणा शरीरं गृहं पूजा ते विषयोपभोगरचना निद्रा समाधिस्थितिः संसारः पतयोः प्रदक्षिणविधिः स्तोत्राणि सर्वाङ्गिरो यद्यत् कर्म करोमि तत्तदखिलं शम्भो तवाराधनम् करचरणकृतं वा कायजं कर्मजं वा श्रवणनयनजं वा मानसं वापराधम् विहितमविहितं वा सर्वमेतक्षमस्व जय जय करुणाब्धे श्रीमहादेव शम्भो। इति श्रीमत्शङ्कराचार्य विरचिता शिवमानस पूजा समाप्ता। रत्नैः कल्पितमासनम् हिमजलैः स्नानम् च दिव्यांबरम् नानारत्न विभूषितम् मृगमदम् मोदांकितम् चंदनम् जाति चंपक बिल्वपत्र रचितम् पुष्पम् च धूपम् तथा दीपम् देवदयानिधि पशुपते हृत्कल्पितम् गृह्यताम् सौवर्णे नवरत्नखण्डरचिते पात्रे घृतम् पायसम्
भक्ष्यं पञ्चविधं पयोदधियुतं रम्भाफलं पानकम् शाकानामयुतं जलं रुचिकरं कर्पूरखण्डोज्ज्वलं तम्बूलं मनसा मया विरचितं भक्त्या प्रभो स्वीकुरु छत्रं चामरयोर्युगं व्यजनकं चादर्शकं निर्मलम् वीणा भेरिमृदङ्गका हलकला गीतञ्च नृत्यं तथा साष्टाङ्गं प्रणतिः स्तुतिर्बहुविधा एतत्समस्तं मया सङ्कल्पेन समर्पितं तव विभो पूजागृहाण प्रभो आत्मा त्वं गिरिजा मतिः सहचरा प्राणशरीरं गृहम् पूजा ते विषयोपभोगरचना निद्रा समाधिस्थितिः सञ्चारः पदयोः प्रदक्षिणविधिः स्तोत्राणि सर्वाङ्गिरो यद्यत् कर्म करोमि तत्तदखिलं शम्भो तवाराधनं करचरणकृतं वा कायजं कर्मजं वा श्रवणनयनजं वा मानसं वापराधम् विहितमविहितं वा सर्वमेतक्षमस्व जय जय करुणाब्धे श्रीमहादेव शंभो। इति श्रीमत्शंकराचार्य विरचिता शिवमानस पूजा समाप्ता। रत्नैः कल्पितमासनं हिमजलैः स्नानं च दिव्यांबरम् नानारत्नविभूषितं मृगमदं मोदाङ्कितं चन्दनम् जाति चम्पकबिल्वपत्ररचितं पुष्पं च धूपं तथा दीपं देवदयानिधि पशुपते हृत्कल्पितं गृह्यतां सौवर्णे नवरत्नखण्डरचिते पात्रे घृतं पायसम् भक्ष्यं पञ्चविधं पयोदधियुतं रम्भाफलं पानकम् शाकानामयुतं जलं रुचिकरं कर्पूरखण्डोज्ज्वलं तम्बूलं मनसा मया विरचितं भक्त्या प्रभो स्वीकुरु छत्रं चामरयोर्युगं व्यजनकं चादर्शकं निर्मलम् वीणा भेरिमृदङ्गका हलकला गीतञ्च नृत्यं तथा साष्टाङ्गं प्रणतिः स्तुतिर्बहुविधा एतत्समस्तं मया सङ्कल्पेन समर्पितं तव विभो पूजागृहाण प्रभो आत्मा त्वं गिरिजा मतिः सहचरा प्राणशरीरं गृहम् पूजा ते विषयोपभोगरचना निद्रा समाधिस्थितिः सञ्चारः पदयोः प्रदक्षिणविधिः स्तोत्राणि सर्वाङ्गिरो यद्यत् कर्म करोमि तत्तदखिलं शम्भो तवाराधनं करचरणकृतं वा कायजं कर्मजं वा श्रवणनयनजं वा मानसं वापराधम् विहितमविहितं वा सर्वमेतक्षमस्व जय जय करुणाब्धे श्रीमहादेव शंभो। इति श्रीमत्शंकराचार्य विरचिता शिवमानस पूजा समाप्ता। रत्नैः कल्पितमासनं हिमजलैः स्नानं च दिव्यांबरम् नानारत्नविभूषितं मृगमदं मोदाङ्कितं चन्दनम् जाति चम्पकबिल्वपत्ररचितं पुष्पं च धूपं तथा दीपं देवदयानिधि पशुपते हृत्कल्पितं गृह्यतां सौवर्णे नवरत्नखण्डरचिते पात्रे घृतं पायसम् भक्ष्यं पञ्चविधं पयोदधियुतं रम्भाफलं पानकम् शाकानामयुतं जलं रुचिकरं कर्पूरखण्डोज्ज्वलं तम्बूलं मनसा मया विरचितं भक्त्या प्रभो स्वीकुरु छत्रं चामरयोर्युगं व्यजनकं चादर्शकं निर्मलम् वीणा भेरिमृदङ्गका हलकला गीतञ्च नृत्यं तथा साष्टाङ्गं प्रणतिः स्तुतिर्बहुविधा एतत्समस्तं मया
संकल्पेन समर्पितं तव विभो पूजा गृहाण प्रभो। आत्मा त्वं गिरिजा मतिः सहचरा प्राण शरीरं गृहं पूजा ते विषयोपभोगरचना निद्रा समाधिस्थितिः संसारः पतयोः प्रदक्षिण विधिः स्तोत्राणि सर्वांगिरो। यद्यत् कर्म करोमि तत्तदखिलं शंभो तवाराधनं करचरणकृतं वा कायजं कर्मजं वा श्रवणनयनजं वा मानसं वापराधं विहितमविहितं वा सर्वमेतत्क्षमस्व। जय जय करुणाब्धे श्री महादेव शंभो। इति श्रीमत्शंकराचार्य विरचिता शिवमानस पूजा समाप्ता। रत्नैः कल्पितमासनं हिमजलैः स्नानं च दिव्यांबरं नानारत्नविभूषितं मृगमदमोदाङ्कितं चन्दनं जाति चंपकबिल्वपत्ररचितं पुष्पं च धूपं तथा दीपं देवदयानिधि पशुपते हृत्कल्पितं गृह्यतां। सौवर्णे नवरत्नखण्डरचिते पात्रे घृतं पायसं भक्ष्यं पञ्चविधं पयोदधियुतं रम्भाफलं पानकं शाकानामयुतं जलं रुचिकरं कर्पूरखण्डोज्ज्वलं तांबूलं मनसा मया विरचितं भक्त्या प्रभो स्वीकुरु। छत्रं चामरयोर्युगं व्यजनकं चादर्शकं निर्मलं वीणा भेरिमृदङ्गका हलकला गीतं च नृत्यं तथा साष्टांगं प्रणतिः स्तुतिर्बहुविधा येतत् समस्तं मया संकल्पेन समर्पितं तव विभो पूजा गृहाण प्रभो। आत्मा त्वं गिरिजा मतिः सहचरा प्राण शरीरं गृहं पूजा ते विषयोपभोगरचना निद्रा समाधिस्थितिः संसारः पतयोः प्रदक्षिण विधिः स्तोत्राणि सर्वांगिरो। यद्यत् कर्म करोमि तत्तदखिलं शंभो तवाराधनं करचरणकृतं वा कायजं कर्मजं वा श्रवणनयनजं वा मानसं वापराधं विहितमविहितं वा सर्वमेतत्क्षमस्व। जय जय करुणाब्धे श्री महादेव शंभो। इति श्रीमत्शंकराचार्य विरचिता शिवमानस पूजा समाप्ता। रत्नैः कल्पितमासनं हिमजलैः स्नानं च दिव्यांबरं नानारत्नविभूषितं मृगमदमोदाङ्कितं चन्दनं जाति चंपकबिल्वपत्ररचितं पुष्पं च धूपं तथा दीपं देवदयानिधि पशुपते हृत्कल्पितं गृह्यतां। सौवर्णे नवरत्नखण्डरचिते पात्रे घृतं पायसं भक्ष्यं पञ्चविधं पयोदधियुतं रम्भाफलं पानकं शाकानामयुतं जलं रुचिकरं कर्पूरखण्डोज्ज्वलं तांबूलं मनसा मया विरचितं भक्त्या प्रभो स्वीकुरु। छत्रं चामरयोर्युगं व्यजनकं चादर्शकं निर्मलं वीणा भेरिमृदङ्गका हलकला गीतं च नृत्यं तथा साष्टांगं प्रणतिः स्तुतिर्बहुविधा येतत् समस्तं मया संकल्पेन समर्पितं तव विभो पूजा गृहाण प्रभो। आत्मा त्वं गिरिजा मतिः सहचरा प्राण शरीरं गृहं पूजा ते विषयोपभोगरचना निद्रा समाधिस्थितिः संसारः पतयोः प्रदक्षिण विधिः स्तोत्राणि सर्वांगिरो। यद्यत् कर्म करोमि तत्तदखिलं शंभो तवाराधनं करचरणकृतं वा
कायजं कर्मजं वा श्रवणनयनजं वा मानसं वा अपराधं विहितमविहितं वा सर्वमेतत्क्षमस्व जय जय करुणाब्धे श्री महादेव शंभो। इति श्रीमत्शंकराचार्य विरचिता शिवमानस पूजा समाप्ता।